सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अपरिग्रहशीलता। कश्चन कविः, काश्मीरदेशः तस्य जन्मभूमिः। तस्य कवेः नाम सर्वत्र ख्यातम् आसीत्, किन्तु सा तु एकस्मिन् सामान्ये कुटीरे वसति स्म। कदाचित् उज्जयिनीतः काचित् विद्वन्मण्डली तं द्रष्टुम् आगता। कुटीरस्य पुरतः एव सर्वेषां मेलनव्यवस्था कल्पिता। नदीतीरे तृणानाम् उपरि उपविश्य विद्वांसः विचारविमर्शं कृतवन्तः। तस्य कवेः पाण्डित्यं दृष्ट्वा सर्वे विद्वांसः नितरां सन्तुष्टाः, किन्तु कवेः वसतिविषये तेषाम् असन्तोषः। एषः तु जगद्विख्यातः कविः विद्वान् च, किन्तु एतस्य वासाय राज्ञा न भवनं कल्पितं न वा सेवकाः व्यवस्थापिताः। एतादृशस्य कवेः निर्धनता सर्वथा न शोभते इति ते अचिन्तयन्। अतः ते सर्वे सम्भूय राजानं दृष्ट्वा तस्य पुरतः स्वस्य असन्तोषं प्रकटितवन्तः। तदा राजा अवदत्, मया अपि सः कविवर्यः अनुरोधपूर्वकं बहुधा प्रार्थितः, किन्तु सः कस्यापि वस्तुनः स्वीकारं न अङ्गीकरोति। यदि अधिकानुरोधः क्रियेत तर्हि एतत् राज्यमेव परित्यज्य गमिष्यामि इति वदति सः। अतः अनुरोधात् बिभेमि अहम्। यदि भवन्तः प्रयासं कुर्युः तर्हि अहं साधनानि दातुं तु अवश्यं सज्जः अस्मि इति। एतदनुगुणं पण्डितगणः राज्ञा दत्तां सामग्रीं स्वीकृत्य तस्य कवेः गृहम् अगच्छत्। एतत् दृष्ट्वा कविः नितरां कुपितः। सः पत्नीम् अवदत्, मद्रे, अस्माकं राज्ञः धनमदः। किम् अत्र स्थित्या वस्तूनि बध्नातु भवति, आवाम् इतः निर्गच्छाव इति। तदा पण्डितगणीयाः क्षमां याचन्तः अवदन्, अस्माकम् अनुरोधस्य कारणतः राज्ञा एताः सामग्र्यः दत्ताः। वयं भवतः अपरिग्रहव्रतं सम्यक् न अवगतवन्तः आस्म। अयं दोषः अस्माकं न तु राज्ञः। तस्मात् कृपया क्षन्तव्याः वयम् इति। परिग्रहः नाम आत्मानि भगवति अस्मिन् समाजे च अविश्वासस्य प्रकटनम्। मम गृहस्य पोषणं भगवान् करिष्यति, अतः अन्येन दत्तं स्वीकर्तुं न इच्छामि अहम् इति दृढस्वरेण अवदत् कविः। तस्य कवेः अपरिग्रहव्रतदार्ढ्यं दृष्ट्वा सर्वे विद्वांसः नतमस्तकाः जाताः। तस्य कवेः नाम कल्लणः इति। राजतरङ्गिणी इत्यस्य श्रेष्ठस्य ग्रन्थस्य निर्माता अस्ति सः एव।